ओंकारबिंदुसंयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरुब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मन्त्रमूलं गुरोर्वाक्यं मुख्यमूलं गुरोर्कृपा। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंदारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपति परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाजिनाथम्। अथ श्रीमद्भागवत महापुराण चतुर्थस्कंध दशमोध्याय। उत्तमंक मृत्यु और ध्रुवंकर जक्षमान संगे युद्ध। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पंगुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। निगमकल्पतरोर्गलितं फलं सुखमुखादमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुर्मुहुः रसिका भुवि भावुकाः। मैत्रेय उवाच प्रजापतेर्दुहितरं शिशुमारस्य वै ध्रुव उपदेमे भ्रमिं नामं तत्सुतो कलवत्सरो। इळायामपि भार्यायां वायोः पुत्र्यां महाबल पुत्रम् उत्कलनामानं जोषित्रत्नम् अजीजनत्। उत्तमस्त्वत्कृतोद्बाहो मृगयायां बलेयसा हतः पुण्यजनेनाद्रौ तन्मातास्य गतिं गता। ध्रुवो भ्रातृवधं श्रुत्वा कोपमर्शं सुचार्पितः जैत्रं चन्दनमास्थाय गतः पुण्यजनालयम्। गतो दीचीं दिशं राजा रुद्रानुचरसेवितान् ददर्श हिमवतृण्यां पुरीं गुह्यकशङ्कुलाम्। दद्मौ शङ्खं बृहद्बाहु खं दिशश्चानुनादयन् जेनोद्विग्नदृशः शत्रुरुपदेव्योऽत्र सन्दृशम्। ततो निष्क्रम्य बलिनो उपदेव महाभटा असहन्तस्तनिन्नादम् अभिपेतुरुदायुधा। स तानापततो वीर उग्रधन्वा महारथ एकैकं जुगपत् सर्वान् अनहन् बाणस्त्रैभिस्त्रिभिः। ते वै ललाटलग्नस्तैर्दिशुभिः सर्व एव हि मत्वा निरस्तमात्मानं मासनं कर्म तस्य तत्। तेऽपि चामुमृष्यन्तः पादस्पर्शं विभोरगः शरैरभिध्यन् जुगपत् द्विगुणं प्रचिकीर्ष्यः। ततः परिघनिस्त्रिंशैः प्राशशूलः परस्पदैः सत्कृष्टिभिर्भुशुण्डिभिश्चित्रवाजैः शरैरपि।
अभ्यवर्षन् प्रकुपिता सरथं सहसारथिम् इच्छन्तस्तत्प्रतीकर्तुम् अयुतानि त्रयोदश औत्तानपादिः स तदा शतसहस्रवर्षेण भूरिणा न उपादृश्यताच्छन्न आसारेण तथा गिरिः हाहाकारस्तदैवासीत् सिद्धीनां दिवि पश्यताम् हतोऽयं मानवः सूर्यो मग्नः पुण्यजनार्णवे न दस्सु जातुधानेषु जयकाशीस्वदो मृधे उदतिष्ठत्रतस्तस्य निहारादिव भास्करः धनुर्विस्फुर्जयन् दिव्यं द्विशतां खेदमुद्वहन् अस्त्रौघं व्यधमद्बाणैर्घनानीकमिवानिलः तस्य ते चापनिर्मुक्ता भित्त्वा वर्माणि रक्षसां कायानाविविसुस्तिग्ना गिरिनशनयोजता भल्लैः सञ्छिद्यमानानां शिरोभिश्चारुकुण्डलैः उरुभिर्हेमतालाभैर्दुर्भिः हारकेयूरमुकुटैरुष्णिश्चैश्च महाजनैः आश्रुतास्तारणभूपो रेजुर्वीरो मनोहरा हता वसिष्ठ इतरे रणाजिरात् रक्ष्यो गणाः क्षत्रियवर्जसायकैः प्रायो बिभ्रुक्मा वयवा विद्रुद्रुवुर्मृगेन्द्रविक्रीडितजुतपाइव अपश्यमानः स तदा ततायिनं महामृधे कञ्चन मानवोत्तमः पुरीं दिदृक्ष नपि नाविशद्विषां न मायिनां वेद चिकीर्षितं जनः इति ब्रुवं चित्ररथः स्वसारथिं दत्तः परेशां प्रतियोगशङ्कितः शुश्रावशब्दं जलधेरिवीरितं नभस्वतो दिक्यु रजन्योद्युत्स्रत् क्षणेनाच्छादितं व्योमो घनानीकेन सर्वतः विस्फुरत्तडितादिक्यौ त्रासयत्स्तनयुत्मुना बभ्रुषुरुधिरौघाश्रु पूयं वेणुमूत्रमेधसः निपेतुर्गगनादस्य कबन्धान्यकृतो नभः ततः खे दृश्यत गिरिर्निपेतुः सर्वतो दिशं गदा परिघ निश्चिंसं मुसला शास्मवर्षिणः अहयो शनि निःश्वासा वमन्तग्निं साक्षिभिः अभ्यधावन् गजामत्ता सिंहव्याघ्रश्च जूथसः समुद्र ऊर्मिभिर्भीम प्लावयन् सर्वतो भुवम् आससाद महाह्राद कल्पन्त इव भीषणः एवं विधन्यनेकानि त्रासनान्यं मनस्विनां ससृजुस्तिग्मकभगतय आसुर्या मायया सुराः ध्रुवे प्रयुक्तामसुरैस्तां मायामतिदुस्तरां निशाम्य तस्य मुनय समासंसन् समागतः मुनयोचु औत्तानपादे भगवान् तव सार्ङ्गधन्वा देवः किणत्वव न वनतार्तिहरो विपख्यान् जन्नामधेयम् अभिधाय निशम्य चाद्धा लोकञ्जसातरति दुस्तरमङ्गमृत्युम् मुनयोचुः औत्तानपादे भगवान् तव सार्ङ्गधन्वा देव क्षिणत्ववनता अर्तिहरो विपख्यान् जन्नामधेयम् अभिधाय निशम्य चाद्धा लोकञ्जसातरति दुस्तरमङ्गमृत्युम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे दशमोऽध्यायः भीमस्यापि रणे भङ्गो मुनेऽपि मतिभ्रमम् यदि शुद्धम् अशुद्धं वा मम दोष न विद्यते। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।